नमस्कारः सुप्रभातम्। अद्यतनी वार्ताः। राज्ये ग्रीष्मकालस्य तरङ्गः निरन्तरं वर्तते। राज्ये ग्रीष्मकालस्य तरङ्गः निरन्तरं वर्तते, तथापि परह्यः कालवैशाखी इत्यनेन किञ्चित् आश्वस्तं प्राप्तं, परन्तु अद्यत्वे अपि ग्रीष्म निरन्तरं भविष्यति। तदपि अद्य तापतरङ्गकारणात् 10 मण्डलेभ्यः नारङ्गीवर्णीय चेतावनी, 11 मण्डलेभ्यः पीतवर्णीय सूचना प्रदत्ता अस्ति, परन्तु 5 दिनाङ्कस्य अनन्तरं राज्ये दिवसस्य तापमानं 2-5 डिग्री सेल्सियस् पर्यन्तं न्यूनीभवितुं शक्नोति इति मौसमकेन्द्रेण पूर्वानुमानं कृतम् अस्ति। यात्री बस् यानं ट्रक् यानस्य पृष्ठे आघातं दत्तवान्। यात्रिवाही बस् यानं जलपानस्थाने स्थितं ट्रक् यानम् आघातितवान्। बालेश्वरमण्डलस्य राष्ट्रीय राजमार्गे 16 क्रमाङ्के बस्ता आरक्षिस्थानस्य अन्तर्गतं वरुणगडिया समीपे दुर्घटना अभवत्। अस्यां दुर्घटनायां 3 यात्रिणः घातिताः अभवन्। घातितानां चिकित्सालये प्रवेशाः कृताः सन्ति। परह्यः रात्रौ 3 वादने भुवनेश्वरतः यात्री बस् यानं दीघानगरं गच्छति स्म। केन्द्रीयमन्त्री विशेषटुडः विमानस्य निरीक्षणं। केन्द्रीयमन्त्री विशेषटुडः विमानस्य निरीक्षणम् अभवत्। ह्यः केन्द्रीयमन्त्री दलकार्यक्रमे भागं ग्रहीतुं विशेषविमानयानेन माल्कानगिरिनगरं प्राप्तवान्। आगत्य उड्डयनदलः आरक्षिजनैः च विमानस्य निरीक्षणं कृतम्। विमानस्य निरीक्षणं प्रति प्रतिक्रियां दत्त्वा केन्द्रमन्त्री अवदत् यत् ओडिशानगरे सर्वकारस्य आरक्षियानस्य आम्बुलेन्स् यानस्य च निरीक्षणं करणीयम्। नवीनपट्नायक ह्यः नामाङ्कनं पञ्जीकरणं कृतवान्। मुख्यमन्त्री नवीनपट्नायक गुरुवासरे बलाङ्गीरनगरस्य कण्टाबाञ्जी विधानसभा आसनतः स्वस्य नामनिर्देशं पञ्जीकरणं कृतवान्। गञ्जामनगरे हिञ्जिली विधानसभा आसनस्य अनन्तरं मुख्यमन्त्री कण्टाबाञ्जी आसनतः नामाङ्कनं ददाति स्म। मुख्यमन्त्री गुरुवासरे प्रातःकाले भुवनेश्वरतः वायुयानेन तुषारविमानपट्टं गतवान्। सुरेश रैना इत्यस्य मातुलस्य पुत्रौ मृतौ। पूर्वभारतीय क्रिकेट क्रीडकः सुरेश रैना मातुलस्य पुत्रद्वयं दुर्घटनायां मृतम्। हिमाचलप्रदेशस्य काङ्गरामण्डले इयं मार्गदुर्घटना अभवत्। दुर्घटनायाः अनन्तरम् अभियुक्तः चालकः स्थानात् प्रत्यागतवान्। ततः आरक्षिजनैः तं गृहीतम्। आरक्षि दुर्घटनाकारणस्य अन्वेषणं कुर्वन् अस्ति। प्रधानमन्त्री मे मासस्य 6 दिनाङ्के ओडिशानगरम् आगमिष्यति। सर्वे दलाः निर्वाचनं प्रचारं कार्यक्रमेषु प्रवृत्ताः सन्ति। अस्मिन् क्षेत्रे भाजपा पृष्ठतः नास्ति। प्रथमम् अमित शाह, तत्कालीन राष्ट्रीय अध्यक्ष जेपी नड्डा तथा गृहमन्त्री विभिन्नस्थानेषु प्रचारं कृत्वा आगामि निर्वाचनस्य कृते प्रचारं कृतवन्तः। पुनः प्रधानमन्त्री नरेन्द्र मोदी भाजपापक्षतः प्रचाराय मे मासस्य 6 दिनाङ्के ओडिशाप्रदेशम् आगच्छति। सैन्यकेन्द्रात् 37 क्षेपणास्त्राणि अपहृतानि। दक्षिण अमेरिकादेशस्य कोलम्बिया देशे चोरीप्रकरणं प्रकाशितम् अस्ति। अस्मिन् विषये सर्वकारस्य चिन्ता वर्धमाना अस्ति। देशस्य सैन्यकेन्द्रद्वयात् सहस्राणि गोलानि, 37 क्षेपणास्त्राणि च अपहृतानि। कोलम्बिया देशस्य राष्ट्रपति गुस्टावो पेट्रो इत्ययं कथयति यत् देशस्य सैन्यकेन्द्रद्वयात् सहस्राणि ग्रानाइड गोलाबारुदानि च अपहृतानि सन्ति। चैम्पियन्स् ट्रॉफी क्रीडितुं पाकिस्तानः भारतम् आह्वयति। पाकिस्तान क्रिकेट बोर्ड आगामि वर्षस्य चैम्पियन्स् ट्रॉफी कृते भारतस्य सर्वाणि मेलनानि एकस्मिन् स्थले भवितुं स्थिरीकृताः सन्ति, परन्तु सुरक्षाव्यवस्था दृष्ट्या भारतीय क्रिकेट बोर्ड पाकिस्तान प्रदेशं भारतीय क्रीडकान् प्रेषितुं न इच्छति। अतः पाकिस्तान क्रिकेट बोर्ड भारतस्य आह्वानं करोति। इति वार्ताः। धन्यवादः। जयतु भारतम्, जयतु संस्कृतम्।